कृतपापो विशुद्धेत किं पुनः शुद्ध कर्म कृत। प्रयागे तीर्थराजे संगमे विहरति मनो नित्यम्। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम्। यत्रा प्लुतानां न यमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्रा श्रितानामृत प्रदाता स तीर्थराजो जयति प्रयागः। कुंभ महापर्वावसरे श्रद्धान्वितेभ्यः उत्साह समन्वितेभ्यः भाषा प्रेमिभ्यः अखिल दर्शकेभ्यः वार्तावल्याः अभिनवे एतस्मिन् अंके अहं गवीश द्विवेदी अभिवादन पुरस्सरं स्वागतं व्याहरामि। आस्थायाः महापर्वख्यापके कुंभ विषयके एतस्मिन् अंके अहं लता वसिष्ठः अपि अभिवादये तीर्थभावान्वितान् सुहृदः दर्शकान्। दर्शकाः, वयं जानीमः एव यत् धर्मध्वजधारिणः आचार्याः साधवः सन्यासिनः किञ्च श्रद्धालवः संगमतटं सततं प्राप्यमानाः सन्ति। तर्हि कुम्भायोजनपर्यन्तं तत्र भवेत् ज्ञानामृतवर्षणमपि। नूनमेव ज्ञानं तु विश्वस्मिन्नपि अस्ति रिक्थरूपं। तत्रापि तीर्थक्षेत्रे ज्ञातं सर्वविधं दृढं जीवन परिवर्तकं च भवति। सत्यमेव। अत एव एतस्मिन् क्रमे तीर्थसम्बद्धं विषयविशेषं ज्ञातुम् अवलोकयामः एतदङ्कीयं सुभाषितम्। तीर्थान्यनुसरन् धीरः श्रद्धानः समाहितः कृतपापो विशुद्धेत किं पुनः शुद्ध कर्म कृत। धैर्य और श्रद्धा से युक्त तथा एकाग्रचित होकर तीर्थों का सेवन करने से व्यक्ति शुद्ध हो जाता है। साथ ही शुद्ध भाव से तीर्थ करने वाले पापाचारी व्यक्ति के भी पाप नष्ट हो जाते हैं। Visiting holy places with patience, devotion and focus purifies the person. Further, when sinful people approach these sites with sincere intentions, their misdeeds are wiped away. तीर्थाटनं तु सर्वैः अपि करणीयमेव। धर्माचरणेन सह लोकाचारांशाः विविध परम्पराः चापि अनेन बुध्यन्ते। आम् दर्शकाः, कार्यक्रमे अधुना अग्रेसरामः अस्माकम् अग्रिमां प्रस्तुतिं प्रवाहि वार्ताः प्रति। यत्र वयं प्रस्तुमः साप्ताहिकीः देश विदेश गताः लोकवार्ताः प्रवाहमयस्वरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मुः भुवनेश्वरे समायोजितस्य ऐषमः 18 प्रवासी भारतीय दिवस सम्मेलनस्य समापनसत्रं सम्बोधितवती। अथ उक्तवती यत् विश्वस्तरे भारतीय महिलानाम् उपलब्धयः अस्माकं कृते गौरवावहाः सन्ति। अत्रान्तरे राष्ट्रपति पदासीना द्रौपदी मुर्मुः विभिन्न क्षेत्रेषु कृतोत्कृष्टतायै प्रवासी भारतीय सम्मानम् अपि प्रदत्तवती। 18 प्रवासी भारतीय दिवस सम्मेलनस्य उद्घाटनं प्रधानमन्त्री नरेन्द्र मोदी कृतवान्। सम्मेलनं सम्बोधयन् प्रधानमन्त्री उक्तवान् यत् प्रवासी भारतीयानां हृत्सु भारतं समवाय सम्बन्धेन तिष्ठति। अत्रान्तरे प्रधानमन्त्री प्रवासी भारतीयेभ्यः विशेष पर्यटक रेलयानस्य प्रवासी भारतीय एक्सप्रेस इत्येतस्य उद्घाटन यात्रामपि हरितध्वजं प्रदर्श्य समारब्धवान्। दिल्ली विधानसभा निर्वाचनाय निर्वाचनायोगः अधिसूचनां प्रकाशितवान्। एतेन सममेव प्रत्याशिनः निर्वाचनार्थं नामाङ्कनमपि समारब्धवन्तः। नामाङ्कनपत्राणाम् अन्वीक्षणं च जनवरी मासस्य 18 दिनाङ्के भविष्यति। तावत् दिल्ली निर्वाचन दिनाङ्कानां घोषणानन्तरं निर्वाचनपराः गतिविधयः अपि अत्र तीव्रीभूताः।
दिल्ली विधानसभा निर्वाचनम् आलक्ष्य भारतीय जनता पार्टी दलस्य केन्द्रीय निर्वाचन समितेः उपवेशने दिल्ली विधानसभा निर्वाचनाय प्रत्याशिनां नामानि आलक्ष्य विमर्शः सञ्जातः। उपवेशने अत्र प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमित शाहः, रक्षामन्त्री राजनाथ सिंहः अथ अन्ये अपि भाजपेति दलस्य नेतारः सम्मिलिताः अभवन्। संयुक्त राज्य अमेरिकादेशे राष्ट्रपतिपदाय शपथग्रहणात् प्राक् डोनाल्ड ट्रम्प इत्येषः सन्तोषदां सूचनां प्राप्तवान्। हश्मनीति प्रकरणे असौ न्यायालयेन अनुबन्धं विनैव विमुक्तः घोषितः। अयोध्या स्थिते श्रीराम मन्दिरे रामलला इति श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठायाः प्रथमवर्षपूर्त्यवसरम् उपलक्ष्य श्रीराम जन्मभूमि तीर्थक्षेत्र न्यासेन उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगी आदित्यनाथस्य नेतृत्वे प्रतिष्ठा द्वादशी इति नाम्ना त्रिदिनात्मकः समारोहः समायोज्यते। संगमनगरे प्रयागराजे भव्य महाकुम्भस्य आयोजनं विधीयमानम् अस्ति। एतस्मिन् क्रमे जगद्गुरोः शङ्कराचार्यस्य स्वामिनः अविमुक्तेश्वरानन्द सरस्वती वर्यस्य अपि नगरप्रवेशः सोत्साहं सञ्जातः। अत्रान्तरे देशविदेशेभ्यः अपि श्रद्धालूनां तत्र गमनं समारब्धम्। जागतिक घटनाक्रमम् अभिज्ञाय अधुना वृत्तप्रस्तुतेः क्रमः अस्ति आसन्नः। वृत्तं च अस्ति कुम्भ महापर्व विषयकम्। तीर्थराज प्रयागे संगम तटे आयोज्यमानम् एतत् महापर्व वैश्विकपटले कीर्तिमानं स्थापयेत्। कथमस्ति महापर्वणः सज्जता, किमस्ति कुम्भ माहात्म्यम् इति जानीमः वयम् एतेन वृत्तमाध्यमेन। विश्वस्य प्राचीनतमा सभ्यता हि अस्ति अस्मदीया भारतीया सनातन संस्कृतिः, यत्र पर्वणां तीर्थोत्सवादीनां च महती विपुला विशिष्टा सुदीर्घा हि अस्ति परंपरा। सनातन संस्कृतेः गौरवपूर्णे पर्वोत्सवप्रिये तीर्थभूते हि इह भारते कुम्भपर्वणः प्रसिद्धिः प्राचीनकालतः एव प्रसरति इति सर्वसिद्धमेव। तावत् ज्योतिषीय गणनानुगुणं विभिन्नेषु कालेषु नियतेषु हरिद्वार प्रयागराज नासिकोज्जैनेति चतुर्षु तीर्थस्थलेषु महाकुम्भानाम् आयोजनं भवति। ततः परं 44 वर्षाणाम् अनन्तरम् अद्भुतः अद्वितीयः अतुलनीयः च संयोगः यदा भवति तदा महाकुम्भस्य महापर्वणः आयोजनं विधीयते। माघे विश्वते जीवे मकरे चंद्रभास्करौ अमावस्यायां तदा कुंभ प्रयागे तीर्थरायके। ऐषमः 44 वर्षानन्तरं महाकुम्भस्य महापर्वणः शुभप्रदः संयोगः सञ्जातः। अतः पौषमासस्य पूर्णिमातिथौ अर्थात् आगामिनः सोमवासरात् महाकुम्भस्य महापर्व एतत् तीर्थराजे प्रयागे समारभते। यज्ञ संस्कृति के विधान के लिए प्रयाग चर्चित रहा है। आनो भद्रा कृतवो यंतु विश्वता, यह संवाद और शास्त्रार्थ की भूमि हुआ करती थी। इस कुंभ में अपनी अपनी बात सब कहते थे, लेकिन दूसरे की बात सुनते भी थे। महर्षि भारद्वाज महर्षि पाराशर सन्निभानां ऋषि मुनीनां तपस्थलित्वेन यज्ञस्थलित्वेन वा अस्ति एषः तीर्थराजः प्रयागः प्रसिद्धः। अथ आदिशंकराचार्यस्य प्रवासधरात्वेन अपि प्रथितस्य एतस्य त्रिवेणीति संगमस्य तीर्थराजस्य चिरकालतः एव अस्ति वर्णिता विशिष्टा महिमा। भारतस्य कुंभ प्रधान भूतेषु तीर्थस्थलेषु विश्वतः भक्तः आगत्य एकसहैव समन्वित संस्कृतेः विश्वबन्धुत्वस्य भावनायाः जनसामान्यस्य च अहलौकिक पारलौकिकी सुख कामना सहैव आस्थायाः अवलोकनं कुर्वन्ति। ऐषमः अतिविशिष्टे हि तीर्थस्थले प्रयागे आयोज्यमाने महाकुम्भस्य महापर्वणः अद्भुते हि एतस्मिन् संयोगे न केवलं देशस्य प्रत्युत जगतः साधुसन्ताः श्रद्धालवः च संगमं प्रयागं समागत्य सोत्साहं पुण्यावगाहनं कुर्वन्ति। देशस्य बौद्धिक राजधानित्वेन प्रथिते एतस्मिन् प्रयागराजे प्राचीनकालतः एव विश्वकल्याणाय वैचारिक विमर्शाः समाचर्यन्ते। अथ इतः निःसृतैः विचारैः देशः उत्कर्षतामार्गः समाश्रितः अस्ति इति धिया आयोज्यमानम् ऐषमः महाकुम्भपरं महापर्व एतत्
आध्यात्मिकता समरसता प्रसारद्वारा जगत् इतोपि लाभान्वितं कुर्यात् इत्येव अस्ति महापर्वणः समनुष्ठानपरः महान् संकल्पः। लतावशिष्टकृतं मुकुलद्विवेदिध्वन्याङ्कृतं वार्तावलिवृत्तं डीडी न्यूज़। सनातन धर्मावलंबिनां महापर्व एतत् सर्वेषाम् उपकाराय कल्पते। आम्, एतस्मिन्नेव महापर्व प्रसंगे संवादार्थम् अस्माभिः सह अस्ति उपस्थितः कश्चन अतिथि विशेषः। कः अस्ति असौ आचार्यः? अवलोकयन्तु अत्र भवन्तः। नमः वार्तावली दर्शकेभ्यः। वार्तावल्याः तृतीया प्रभागान्तरवर्तिनि संवादक्रमे अद्य अस्माभिः सह प्रयागराजतः अध्यन्तर्जालं सम्पृक्तः अस्ति प्रसिद्धः विद्वान् अथ संस्कृतकविः सहैव भारतीयज्ञानपरम्परायाः सम्पोषकः आचार्यः प्रोफेसर राजेन्द्र त्रिपाठी रसराजवर्यः। महोदय, सर्वप्रथमं वार्तावल्याः एतस्मिन् संवादक्रमे हार्दिकं स्वागतं करोमि। नमस्कारः। नमस्करोमि। महोदय, सर्वप्रथमं वयं ज्ञातुमिच्छामः यत् महाकुम्भविषये भारतीयज्ञानपरम्परायां तु बहु किमपि वर्णितमस्ति। वस्तुतः कीदृशमस्ति महाकुम्भस्य माहात्म्यं? संस्कृतसाहित्ये कुंभ महोत्सवस्य संदर्भे कथा प्रसिद्धास्ति यत् यथा देवासुर संग्रामे यदा समुद्र बंधनात् अमृत कलशः संप्राप्तः तदा तस्य रक्षार्थम इंद्रात्मजः जयन्तः कलशम् उक्षिप्य पलायितः। भारतस्य यत्र यत्र स अमृत कुंभः स्थापितः तत्र तत्र कुंभोत्सवः अद्यापि मन्यते। तीर्थराजे प्रयागे अमृत कलशः स्थापितः। इयं कथा प्रचलिता अस्ति। सत्यं। यथा कुंभ शब्दस्य सार्थकतां प्रस्तौमि। यथा कुम्भं भूमिं कुत्सितं वा कुम्भति पूरयति। कुंभ शब्दः कलशः घटः इति अर्थं प्रकटयति। कुभि पूरणे धातु से कुंभयति अमृतेन पूरयति सकल क्षुत पिपाशादि दुग्धजातं निर्वर्तयति इति कुंभ। तीर्थराजे प्रयागे 12 वर्षे कुंभोत्सवः मन्यते। अस्मिन् तीर्थे प्रतिवर्षे माघ मासे कल्पवासः माघ में मेलापकः आयोज्यते। 12 वर्षे महाकुंभोत्सवस्य आयोजनं भवति। अस्मिन् वर्षे प्रयागे तीर्थराजे कुंभोत्सवस्य आयोजनं भवति। प्रयागः प्रारंभकालात् एव तीर्थराजा प्रयागराजा इति कथ्यते। ऋग्वेदस्य एकः मन्त्रः प्रसिद्धः अस्ति। सिता सिते सरिते यत्र सज्जते तत्राप्लुतासौ दिवमुत्पतन्ति ये वै तन्मं विसरन्ति धीरास्ते जनासो अमृतत्वं भजन्ते। प्रयागराज शब्द इदानीं प्रयागराज जनपदोऽस्ति, किन्तु ब्रह्मपुराणे प्राचीन कालात् एव प्रयागराज तीर्थराज यथा प्राधान्यात् राज शब्दवान प्रकृष्टत्वात् प्रयागोशो प्रयागः प्रकृष्टो यागः स प्रयागः इति कथ्यते। स्कंद पुराणे प्रकृष्टं सर्वयागेभ्यः प्रयागम् इति कथ्यते। प्रयागस्य नामकरणं हरिणा भगवान् शिवेन कृतम् इति स्कंद पुराणे उल्लेखः दृश्यते।
दृष्ट्वा प्रकृष्टं यागेभ्यः पुष्टभ्यो दक्षिणादिभिः प्रयागम इति तन्नाम कृतं हरिहरादिभिः स्पष्टम उल्लेखः अत्र दृश्यते प्राप्यते। वस्तुतः भारतस्य ऐक्यं स्थापयितुं कुम्भस्य प्रयाग तीर्थे ऋषयः महर्षयः बहवः तपश्चरन्ति। बहु प्राचीनकालादेव तपश्चर्या जायते। ब्रह्म पुराणे कथितं पृथिव्यानि यानि तीर्थानि पुर्यः सप्त या पुनः येषां स्नातुं समायान्ति माघे मासि नरोत्तम। ज्ञायते एव यत् ऐषमः महाकुम्भस्य आयोजनं जायमानम् अस्ति। तो संस्कृतजगति विशेषरूपेण संस्कृताचार्येषु, संस्कृतछात्रेषु, संस्कृतप्रेमिषु वा कीदृशः उत्साहः अस्ति? बहवः उत्साहः दृश्यते अस्मिन् प्रयागक्षेत्रे। न केवल प्रयागक्षेत्रे अपितु समस्त भारते विश्वेपि महाकुम्भोत्सवस्य उत्साहः दृश्यते। अस्मिन् प्रयागेस्मिन् श्रुतेषु मार्गेषु वीथिकासु सम्पूर्ण नगरे चित्राणि विविधानि चित्राणि विविधानि मूर्तयः अत्र दृश्यन्ते प्राप्यन्ते। मन्ये उत्तर प्रदेश संस्थान द्वारा आयोजनं क्रियते। गंगराज झा संस्कृत राष्ट्रीय केंद्रीय विश्वविद्यालय द्वारा आयोजनं भवति। संगोष्ठी आयोज्यते। अनेकानि कार्याणि भवन्ति। प्रयागराज कुंभकथा इत्याख्यं पुस्तकं भवान् रचितवान्। वस्तुतः किमस्ति एतस्मिन् ग्रन्थे सन्निविष्टम्? इदं मम पुस्तकं प्रयागराज कुंभकथा मम पार्श्वे मम हस्ते शोभनम्। अस्मिन् पुस्तके प्रयागराज कुंभकथायाः सन्दर्भे याः कथाः वर्णिताः सन्ति, यथा समुद्र देवतासुर संग्रामे समुद्र मंथने अमृत कलशस्य यत् प्राप्तिः भवति, तत्कथाम् आश्रित्य कथा वर्णितं पुस्तकेऽस्मिन्। कद्रू विनुता या कथा वर्णिता महाभारते, तस्याः कथायाः वर्णनं दृश्यते पुस्तकेऽस्मिन्। संक्षिप्त रूपेण नाम कुंभ संबद्धानां विविध कथानां संकलनम् अत्र इह पुस्तके विद्यते। महोदय, भवान् तु प्रसिद्धः संस्कृतकविः अस्ति। वयम् इच्छामः यत् कुंभ संबद्धाम् एकां रचनां भवान् अस्माकं दर्शकेभ्यः, संस्कृतप्रियेभ्यः, विशेषरूपेण काव्यप्रियेभ्यः श्रावयतु इति। अवश्यमेव। महाकुंभोत्सवः पुण्ये प्रयागे पावयति लोकम्। महाकुंभोत्सवः पुण्ये प्रयागे पावयति लोकम्। समायातुं प्रयागे दर्शनार्थं सूचयति विश्वम्। प्रयागे 12 वर्षे समायातोऽस्ति शुभ कुंभः। अखंडं भारतं संयुज्य ऐक्यं मोदयति नित्यम्। अखंडं भारतं संयुज्य ऐक्यं मोदयति नित्यम्। द्वितीय रचना प्रयागे तीर्थराजे संगमे विहरति मनो नित्यम्। प्रयागे तीर्थराजे संगमे विहरति मनो नित्यम्। तटे गंगा जले यमुना जले
रमयति मनो नित्यम् यदा कुम्भोत्सवश्चायाति द्वादश वार्षिके जाते यदा कुम्भोत्सवश्चायाति द्वादश वार्षिके जाते दिवारात्रं प्रयागे मेलनं विहरति मनो नित्यम् प्रयागे तीर्थराजे संगमे विहरति मनो नित्यम्। बहु शोभनं महोदय। एतस्मै कुंभ विषयकाय संवादाय भवान् अस्मभ्यं समयं कल्पितवान्। तदर्थं वार्तावलीगण पक्षतः दूरदर्शन परिवार पक्षतः च भवते हार्दिकान् धन्यवादान् विज्ञापयामि। नमो नमः। सादरम्। शोभनः संवादः। महोदयेन श्राविता रचना अपि कर्णप्रिया। वस्तुतः काव्यं सर्वत्र अपि रससञ्चारं करोति। तत्रापि वाद्यादि संगीत संवलितं काव्यं यदि स्यात् तर्हि आनन्दः द्विगुणितः भवति। कुतो न दर्शकानाम् आनन्दाय एव कल्पितः अस्ति अस्माभिः संस्कृत संगीत निर्झरी क्रमः। आम्, अयि दर्शकाः, संस्कृत संगीत निर्झरी क्रमं पश्यन्तः नन्दन्तु भवन्तः। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। श्रुतिप्रिया प्रस्तुतिः। नितरां वर्धतात् संस्कृत संगीत क्रमः एषः। यद्यपि वार्तावल्याः सर्वेपि प्रभागाः उत्तमाः सन्ति, तथापि प्राणभूतः भवति एषः संगीतप्रभागः। भवन्तः एतद्विषये अथ समग्र कार्यक्रमविषये स्वप्रतिक्रियाः अवश्यं विलिख्य अस्मान् प्रेरयन्तु, परामृशन्तु च। प्रतिक्रियादिलेखनाय अधोलिखितानि सम्पर्कस्थलानि आश्रयणीयानि भवतु नाम। वृत्तप्रस्तुतिक्रमे समक्षम् उपस्थिता अस्ति अङ्कसमाप्तिवेला। तावत् धर्मम् आचरन्तः श्रद्धाभावान्विताः सन्तः भारतीय परम्पराणां माहात्म्यं जानन्तु भवन्तः, अन्यान् च बोधयन्तु। अग्रिमे सप्ताहे पुनरागन्तुं च आज्ञापयन्तु अस्मान्। भवेत् तावत् शुभं मङ्गलं च। नमो नमः। शोभितलिङ्गम्